ॐ श्रीपरमात्मने नमः अथ श्रीविष्णुसहस्रनामस्तोत्रम् यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे विष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय रूपा विष्णवे प्रभविष्णवे वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवा को धर्मः सर्वधर्माणां भवतः परमो मतः किञ्जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायं स्तुवन्नमस्यंश्च यजमानस्तमेव च अनादिरिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत् ब्रह्मण्यं सर्वधर्वज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षंस्तवैरर्चैर्नरः सदा परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्म परमय्यः परायणं पवित्राणां यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते मे वे शृणुपापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वशिवस्थानुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता शंभुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्त्वष्टास्थविष्ठस्थविरोद्ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः पवित्रं मङ्गलम् वरम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यकर भो भूगरभो माधवो मधुसूदनः ईश्वरो विक्रमेधन्वि मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहसंवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरसिद्धसिद्धिस्सर्वादिरच्युतः वृषाकपि रमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकरमा वृषाकृतिः रुद्रो बहुश्रबभ्रुर्विश्वयोनिशृजश्रवाः अमृतशाश्वतस्थानुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो नु जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षस्तुराध्यक्षो धर्माध्यक्षकृता कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेत विश्वयोनिःपुनर्वसुः उपेन्द्रो वामनः प्रांशूरमोगशुचिरूर्जितः अतीन्द्रःसङ्ग्रहः सर्वोधृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुश्रीमानमेयात्मा महादृधुक महेश्वासो महीभरता श्रीनिवासस्सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोऽहंसस्तु पर्णो भुजगोत्तमः हिरण्यनाभस्तुतपाः पद्मनाभप्रजापतिः अमृत्यः सर्वदृक्सिं वः सन्धिमां स्थिरः अजो दुर्मर्षणश्चास्ताविश्रुतात्मा सुरारिहा गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषसृग् वाचस्वतिरुदारथीः अग्रणीर्ग्रामणि श्रीमा नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षःसहस्रपात् आवर्तनो निवृत्तात्मा संवृतः प्रमर्दनः अहःसंवर्तको वह्निरणिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभृग्विभु सत्कर्ता सत्कृतस्साधुर्जन्धुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थस्सिद्धसङ्कल्पस्सिद्धिदस्सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपरवा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपश्शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुरभास्करद्युतिः अमृतांशुद्भवो भानुःशबिन्दुस्सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावरतो नैकमायो महाशनः व्यक्तरूपश्च सहस्रजिदनन्तजित इष्टो विशिष्टशिष्टेष्टशिखण्डीनौषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपानिधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्दस्कन्दधरोधुर्यो वरदो वायुवाहनः वासुदेवो बृहद् भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारशूरश्शौरिरजनेश्वरः अनुकूलश्शतावरतः पद्मीपद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मी समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरस्सः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देव श्रीगर्भः परमेश्वरः करणं कारणं करता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयोनयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः हिरण्यगर्भशत्रुघ्नो व्याप्तो ऋतुः परमेष्ठी परिग्रहः परमेष्ठीपरिग्रहः उग्रस्संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामघः महा। नक्षत्रणेमिर्नक्षत्रीक्षमः क्षामः समीहनः यज्ञयिज्यो महेजश्च क्रतुस्सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतस्सुमुखः सुहृत मनोहरो जितः क्रोधो वीरबाहुर्विदारणः स्वापनस्वशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सरो वत्सि धनेश्वरः धर्मगुब्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिस्सत्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिरगोप्ताज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरु विनयो विनयोजयः सत्यसन्धो दाशारः सात्वताम् जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिर्णन्तात्मा महोदतिशयोऽन्तकः अजो मित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मे दिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाश्रृङ्गः कृतान्तकृतो महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधास्वाङ्गो जितः कृष्णो दृढस्सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान्भगः नन्दीवनमालीहलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविणः प्रदः दिवि स्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः सामनिर्वाणम् भेषजम्भिष संन्यासकृच्छमश्शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गश्शान्तिदस्रष्टा पुमुदः कुवलेशयः गोहितो गोपतिरगोप्ता बो वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासश्रीपतिश्रीमताम्बरः श्रीधश्रीश्रीनिवासश्रीनिधिश्रीविभावनः श्रीधर श्रीकरश्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्माविधेयात्मा सत्कीर्तिच्छिन्नसंशयः उदीर्णः सर्वतश्चक्षूरणीशशाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालने विनिहावीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामेकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मण्यो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महो महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणः प्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिस्सत्कृतिस्सत्ता सद्भूतिस्सत्परायणः शूरसेनो यदुश्रेष्ठः संनिवासः सुयामुनः भूतावासो वासो वासुदेवः सर्वासुनिलयो नलः दर्पहा दर्पदो दर्प दृग्तो दुर्दरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिश्शताननः एको नैकसवः कः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृताशीरचलश्चलः अमानीमानदो मान्यो लोकस्वामी स्वामी त्रिलोकधृक सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजोवृषोद्युतिधरः सर्वशस्त्रवृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावरतो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभाङ्गो लोकसारङ्गस्तु इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवस्तुन्दरस्तुन्दो रत्ननाभस्सुलोचनः अर्को वाजसनशृङ्गे जयन्तः सर्वविजये सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारदो महागरतो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः परजन्यः पावनो निलः अमृताशोऽमृतवपुः सर्वज्ञः मुखः सुलभः सुव्रतःसिद्धः शत्रुजिच्छत्रुदा पुनः न्यग्रोधो दुम्बरोश्वत्थश्चाणूराध्रणिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरणगोचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वस्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगे योगेशः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियारोहोर्हप्रियकृत्प्रीतिवर्धनः विहाय स गतिर्ज्योतिर्सुरुचिर्हुतभुग्विभुः रविर्विलोचनसूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदा मर्षि लोकाधिष्ठानमद्भुतः सनात्सनातनतमः कपिलः कपिलप्ययः स्वस्तिदः स्वस्तिभुक् स्वस्ति, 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 स्वस्ति दक्षिणः हरौद्रः कुण्डलीचक्रीविक्रम्यूर्जितशासनः शब्दातिगशब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरहारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पनः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यद्या यज्ञाङ्गो यज्ञवाहुनः यद्या यज्ञभृद्यज्ञकृद्यज्ञभृग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नाद एव च आत्मयो निःस्वयं जातो वैखानः सामगायनः देवकीनन्दनस्रष्टा क्षितीशः पापनाशनः शङ्खवृन्दकीचक्रीशारङ्घन्वा गदाधरः रथाङ्गपानिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्या प्रकीर्तितम् य इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रे हचमानवः वेदान्तगो वेदान्तगोब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्योधनसमृद्ध स्यात् सुखमवाप्नुयात् धर्मार्थे प्राप्नुयाद्धर्ममर्थार्थे चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्यस्तोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत्प्रकीर्तयेत् यशः प्राप्नोति विपुयं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयप्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दते भवत्य रोगोऽद्युतिमान् बलरूपगुणान्वितः रोगार्तोमुच्यते रोगाद्बद्धोमुच्यत भयान्मुच्येत आपदः दुर्गान्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नामसहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा यातिब्रह्म सनातनम् न वासुदेवभक्ता विद्यते क्वचित् जन्ममृत्युजराव्याधिभयन्नैवोपजायते इमंस्तवमधीया इमं श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखश्शान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न ना लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः सचन्द्रार्कनक्षत्रा खन्दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं स यक्षो रगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूता निधातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकषः त्रीन् लोकान् भूतात्मा भुङ्क्ते विश्वभुगव्ययः इवं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्यैच्छेत्पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ॐ तत्सदिति श्रीमहाभारते शतसाहस्रयां संहितायां वैयासिक्यामानुशासनिके परगणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रम् हरि ओम् तत्सत् हरि ओं दत्सत् हरि ओं दत्सत् श्रीकृष्णार्पणमस्तु